शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परिचमभयदण्डं च वाजेवान्तं नागं पाशं च घण्टं प्रलयुतवाहं शाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिगुरुं पार्वतीशं नमामि। ओङ्काररूपिणां देवं नगजप्राणवल्लभं महेश्वरं महात्मानं शिवं शान्तं परत्परं वामदेवं शशाङ्कां काम्याज्ञपुण्यफलप्रदं लिङ्गरूपिणमीशान्यां ध्यायेमीश्वरमव्याय। नमः शाम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवताराय च। आपातालनमस्थलं न पूर्णं ब्रह्माण्डम् अनुस्फुरत् ज्योतिस्फटिकलिङ्गामौली विलासत्पुण्येन्द्र वास्तामृते आश्लोकमितमेकमीश मनुष्यां दुर्गान् वाकान् जपान् ध्यायेत् द्रिविधसिद्धये गुरोत्पदं विप्रोपचिन्त्य जीवं ब्रह्माण्डव्याप्तदेयावसित निमरुच भशमानभुजं कण्ठे कण्ठे कालकपर्ता कलिता शशिकलच्छण्डकोदण्डहस्ता रक्षो रुद्रक्षमालासु ललिता वापुषं शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रा सुप्तपकटितविभवान् प्रयच्छन्तु सौख्यं। नमस्ते यस्तु भगवान् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः। साध्योजातं प्रपद्यामि साध्योजाताय वै नमो नमः। भवे भवे नति भवे भवस्मान् भवद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कालविकारणाय नमो बालाय नमो बालविकारणाय नमो बालप्रमादनाय नमो मनन्नाय नमो अघोरभ्यो तघोरभ्यो घोरघोरातरभ्यो अघोरभ्यो तघोरभ्यो घोरघोरातरभ्यो सर्वभ्यो सर्वसार्वभ्यो नमस्ते अस्तु रुद्ररूपेभ्यो। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशान्यः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्म शिव मे अस्तु सदाशिवम्। ॐ निदानपतये नमः। ॐ निदानपदन्तिकाय नमः। ॐ उज्ज्वाय नमः। ॐ उज्ज्वलिङ्गाय नमः। ॐ हिरण्याय नमः। ॐ हिरण्यलिङ्गाय नमः। ॐ सुवर्णाय नमः। ॐ सुवर्णलिङ्गाय नमः। ॐ दिव्याय नमः। ॐ दिव्यलिङ्गाय नमः। ॐ भवाय नमः। ॐ भवलिङ्गाय नमः। ॐ शार्वाय नमः। ॐ शार्वलिङ्गाय नमः। ॐ शिवाय नमः। ॐ शिवलिङ्गाय नमः। ॐ ज्वालाय नमः। ॐ ज्वाललिङ्गाय नमः। ॐ आत्माय नमः। ॐ आत्मलिङ्गाय नमः। ॐ परमाय नमः। ॐ परमलिङ्गाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। आगमातन्तु देवानां गमनान्तन्तु राक्षसं कुरु घण्टारवं तथा देवता वानराञ्जनम्। आगमातन्तु देवानां गमनान्तन्तु राक्षसं कुरु घण्टारवं तथा देवता वानराञ्जनम्। ॐ नमः शिवाय। ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैनं महाकालम् ओङ्कारम् अमलेश्वरम् प्रज्ञाल्यं वैद्यनाथं च डाकिन्यं भीमशङ्करं प्राकिन्यं भीमशङ्करं सेतुवन्दे तु रामेश्वरम्। नागेशं दारुकावने वारणासं तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं च घृष्णेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः। नमः शिवाय। ॐ नमः शिवाय। ॐ भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने। कालकालाय रुद्राय नीलग्रीवाय मङ्गलं। वृषारूढाय भीमाय व्याघ्रचर्मम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम्। भस्मधूलितदेहाय व्यालयाज्ञोपवीतिने रुद्राक्षमालभूषाय वामकेशाय मङ्गलम्। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने। कालकालाय रुद्राय नीलग्रीवाय मङ्गलम्। वृषारूढाय भीमाय व्याघ्रचर्मम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय।